I'm done. Hare Krishna Mataji, I'll take leave. Hare Krishna Prabhuji, Dandavat Pranam. Sorry, I'm late. Hare Krishna. Hare Krishna, dear devotees. I would request all the reciters to rename your means your name with the charter name so that it would be easy for me to locate you.
Hare Krishna, dear devotees. I welcome all of you on behalf of ISKCON Mangalore to this Sloka recitation program. On the auspicious day of this Ekadashi, we are going to recite the entire 700 slokas which directly came from Lord's lotus mouth. It's very auspicious to recite on this Bhagavad Gita shlokas on Ekadashi day with the association of devotees. Please stay muted and follow the reciter. At the end of the each chapter, all of us
will recite Hare Krishna Mahamantra. We'll chant Hare Krishna Mahamantra twice and continue to the next chapter. Hare Krishna. Let us start with the prayer. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimirandhasya Jnananjanashalakaya Chakshurvunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guru Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Shri Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Namavom Vishnu Padaya Krishna Prestaya Bhutale Shrimate Bhaktivedanta Swamin iti namine Namaste Saraswate Deve Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine Vancha Kalpatarubhyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha. He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanusute Devi Pranamami Hari Priye. Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaura Bhakta Vrinda. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Let us start with Gita Mahatmya. Hare Krishna Prerna Mataji, my voice is loud and clear. Yes, Mataji. Okay, thank you. Atha Gita Mahatmya Gita Shastram Idam Punyam Ya Pathet Prayathat Puman Vishnu Padam Avapnoti Bhaya Shokadivarjitaha. If one properly follows the instructions of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in this life, and one's next life will be spiritual. Gita dhyayana shilasya pranayama parasya cha naiva santihi papani Purva Janma Kritani Cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine Sakrit Gitambhasi Snanam Samsaramalanashanam. One may cleanse himself daily by taking a bath in a water. But if one takes bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya
किं मन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखा पद्माद्विनिसृता. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures, but this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. भारतामृता सर्वस्वं विष्णुर्वक्त्राद्विनिसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्मा न विद्यते. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself. सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महात्. This Gita Upanishad, Bhagavad Gita, the essence of all the Upanishads, is just like a cow, and Lord Krishna, who is famous as a cow boy, is milking this cow. Arjuna is just like a calf, and learned scholars and pure devotees are to drink the nectarian milk of Bhagavad Gita. एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एवा एको मन्त्रस्तस्य नामानि यानि कर्मापि एकं तस्य देवस्य सेवा. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Shri Krishna. Let there be only one hymn, the mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of the Supreme Personality of Godhead. Hare Krishna. Yes, Supriya Mataji, can you please start sharing the screen from chapter 1? Yes, ma'am. Yes, Lajita Mataji, can you please unmute? Yeah, ma'am. Yeah, you can Hare start. Krishna. Shall I start, ma'am? Yes, Mataji, please start. Bhagavad Gita Yatharupa Pratamodhyayah Arjuna Vishada Yogaha Kurukshetra Ranarangadalli Senavalokanam Dhritarashtra Huvacha Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Mamaka Pandavaschaiva Kimakurvuta Sanjaya Sanjaya Huvacha Dushtva Pandavanikam Vyudam Duryodhanastada Acharyamupasanghamya Raja Vachanamapravit Paschetam Panduputranam Acharya Mahatim Chamum Vyudam Drupada Putrena Tava Shishena Dhimata Atra Shura Maheshwasaha Bhimarjuna Samayuti Yudhano Viratascha Drupadascha Maharata Tushtvaketu Chekitanaha Kashirajascha Viryavan Puruchit Kunti Bojascha Saivescha Narapungava Yuddhamanuscha Vikrantaha Uttamojascha Viryavan Subhadro Dropadeyascha Sarvaheva Maharataha Asmakam tu Vishistaye Tani Bodha Vidottamaha Nayaka Mama Sainyasya Sangartam Tan Pramimite Bhavan Bhishmascha Karnascha Krupascha Samitinjayah Ashwattama Vikarnascha Somadakti Sadaivacha Anye cha Bahava Shuraha Madakte Tekta Jivitaha Nana Shastra Praharana Sarve Yutta Visharadaha
अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषं बलं भीमाभिरक्षितं हयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तु सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृन्दा पितामहः सिंहनादं विनोदश्चेत् शङ्खं दद्मो प्रतापवान् तथा शङ्खश्च प्रेयश्च पणवानकगोमुखः सहस्रैवाभ्यहन्युं स शब्दातुमुलोऽभवत् तथा श्वेते हरे युक्ते महति सैन्दने स्थितो माधवा पाण्डवाश्चैव दिव्यो शङ्खो प्रदत्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मा महाशङ्खं भीमकर्मा वृकोदरः अनन्ता विजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुला सह देवश्च सुघोषो मणिपुष्पको काशश्च परमेश्वासः शिखण्डी चापहारतः दुष्टद्युम्नो विराटश्च सात्याकी च पराजितः द्रौपदो द्रौपदेयश्च सर्वश्च पृथिवीपते सौभद्रश्च महाबाहो शङ्खं दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यानुनादयान् अथा व्यवस्थितान् दृष्ट्वा राष्ट्रान् कृपीध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम पाण्डव ऋषिकेशं तदा वाक्यम् इदामाह महीपते अर्जुन उवाच सेनायोरुभयोर्मध्ये रथं स्थापय मे अच्युत यावदेता निरीक्षेऽहं योधा कामानवस्थितान् कैमर्य सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानेन वीक्षेऽहं य एतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकित्सवः सञ्जय उवाच एवमुक्त ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये Hare Krishna Mataji, you are muted. Please unmute and start. Just now. Yes. Please unmute. Okay, 1 second. Sorry. Shall I start, ma'am? Yes, yes. भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षितम् उवाच पार्थ पाश्चेतान् समवेतान् कुरुनिति तत्र पश्य स्थितान् पार्थ पिता नता पितामहान् आचार्य तुमुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिंस्ततः श्वशुरान् सुहृदयश्चैव सेनायोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषिधन्निद्रमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समपस्थितं सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तत् त्वक्चैव परिदह्यते न च शक्नोमवस्थितं भ्रमतीव च मे मनः निमितान्ति च पश्यामि विपरीतानि केशव न च श्रेयोनुमस्माभिः हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगे जीवितेन वा यशो मते काङ्क्षितं नो राज्यं भोगा सुखानि च ता इमेव स्थिता युद्धे प्राणस्त्यक्त्वा धनानि च आचार्यं पितरा पुत्रो तदैव च पितामहः मातुला श्वशुरा पौत्रो शालं सम्बन्धिनस्तदा एतत् अन्तुमिच्छामि गतोऽस्मि मधुसूदन अपि त्रैलोक्यराजस्य एतं किं नो मही कृते निहत्य धार्तराष्ट्रान् का प्रीति सा च जनार्दन पापमेवाश्रयं तस्मान् हत्वे तथा
हत्वेतना तताहिनः तस्मन्नर्हा वयं हन्तुं दात्रराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिना साममाधव यद्यपेतेन पश्यन्ति लोभोपतनचेतसः कुलक्षया कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापदस्मानिवर्तितुं कुलक्षया कृतं दोषं प्रपश्याति जनार्दनः कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मो विभवत् सुतः अधर्मो विभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्ट्वास्तु वाष्णेय जायते वर्णसङ्करः सङ्करो नरकायेव कुलज्ञानं कुलस्य च पतन्ति पितरो हेषं लुप्तो पिण्डोदरक्रिया दोषरहिते कुलज्ञानं वर्णसंकारकारके उत्सुदन्ते छातिधर्म कुलधर्मश्च शाश्वतः उत्सन्न कुलधर्माणं मनुष्यानं जनार्दन नरके नियतं वासो बिभत् भवतीत्यानुशुश्रुमः अहोबत् महत्पापं कर्तुं व्यवस्थिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यता यदि मामा प्रतीकारम् अशस्त्रं शस्त्रप्राणयः दातराष्ट्रारणे हंस्युं तन्मे क्षेमातरं भवेत् सञ्जय उवाच एवामुक्त्वार्जुना सङ्ख्ये ततोपविश्यत् विसृज्य सशरं चापं शोकसंविघ्नमानसा ॐ तत्सिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगनामः प्रथमोऽध्यायः। Hare Krishna, कृष्ण Hare हरे Krishna, कृष्ण Krishna कृष्ण Krishna, कृष्ण Hare कृष्ण Krishna, हरे Krishna हरे Hare Hare, Hare Ram, Hare हरे Ram, हरे Ram राम Ram, हरे Hare हरे Hare, Krishna Hare Krishna, Krishna कृष्ण Krishna, Hare कृष्ण Hare, Hare हरे Ram, हरे Hare Ram, Ram Ram, हरे Hare राम Hare, हरे राम हरे राम Krishna राम Krishna, राम Hare हरे Hare, हरे Hare Ram, Hare Ram, Ram Ram, Hare Ram, Hare Ram, Ram Hare Hare. Hare Krishna Prerana Mataji. Can you please start? Hare Krishna, Krishna Krishna. Krishna Mataji, am I audible? Yes, yes, Mataji. Yes, Mataji, I will start. Ata द्वितीयोऽध्यायः संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुना क्लैभ्यं मा स्मगमः पार्थ नैतत्त्वत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्मम् अहं संख्ये द्रोणं च मधुसूदना इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदना गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्युम् अपि हलोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मा कतरन्नो गरीयो यद्वा जयेम यदि वा नु जयेयुः यानेव हत्वा न जिजीविषाम तेव स्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणमपि चाधिपत्यम् संजय उवाच एवम् उक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम्
उक्त्वा तूष्णीं बभूवः। तम् उवाच ऋषिकेशः प्रहसन्निव भारत, सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे, गतासु न गतासूंश्च नानुशोचन्ति पंडिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः, न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा, तथा देहान्तरः प्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः, आगमापायिनो नित्याः तां स्थितिक्षस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ, समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नाशतो विद्यते भावो न भावो विद्यते सतः, उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं, विनाशमव्ययस्यास्य हरे कृष्णा। Hare Krishna, Mataji. Am I What is audible? Am I audible, Mataji? Yes, yes, you are audible, Mataji. Okay. अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः, अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत। य एनं वेति हन्तारं यश्चैनं मन्यते हतम्, उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन् नायं भूत्वा भवितवा न भूयः। अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिमानां नित्यं य एनमजमव्ययम्, कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि, तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः, न चैनं क्लेद्ययन्त्यापो न शोषयति मारुतः। अच्छद्योऽयं मदह्योऽयम् अक्लेद्यो शोष्य एव च, नित्यसर्वगतः स्थाणुरचलोऽयं सनातनः। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते। तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं, तथापि त्वं महाबाहो नैनं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च, तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत, अव्यक्तनिधनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः, आश्चर्यवच्चैनम् अन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत, तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं,
सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ च्वेत्त्वमिमां धर्म्यं संग्रमामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादंश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं तथो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिर् एकेह कुरु नन्दन बहुशाखा हि अनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरतः पार्थ नान्यद् अस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेद निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्थे मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेणाह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणाफलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्तनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यथा स्थास्यति निश्चला समाधवचला बुद्धिः तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्परः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र नाभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं
कूर्मोऽग्नानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगास्तेषूपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यावतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर् अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावामिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानामचलप्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमां शरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे हरे राम राम हरे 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 कृष्ण हरे कृष्ण हरे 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 राम हरे कृष्ण कृष्ण हरे कृष्ण कविता नागेंद्र हरे कृष्ण अथ तृतीयोऽध्यायः अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिः जनार्दना तं किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भं नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशं कर्म सर्वः प्रकृतिजैर्गुणैः
कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते यस्वीन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः यज्ञार्थात् कर्मण्योऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसंज्ञा समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यत्वं मेषवोऽस्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्त्या न प्रदायेभ्यो यो भुक्तेस्तेन एव सः यज्ञाशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयया अगायुरीन्द्रया रामो भोगं पार्थ स जीवति यस्मात् मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मनैव च सन्तुष्टा तस्य कार्यं न विद्यते नैव तस्य कृतेनार्तो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मण्यैव हि संसिद्धि मास्तिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हति यद्यदाचरति श्रेष्ठा तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकोस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सेन्द्रियुरिमे लोकां न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः चिकीर्षु लोकसङ्ग्रहं न बुद्धिभेदं जनयेद अज्ञानं कर्म सञ्जिनां जोचयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मा विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्सविदो मन्तान् कृत्सविन्ना विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्यादात्मचेतसा निराशीर्नो ममो भूत्वा युद्धस्य विगतज्वरः ये मे मतमिदं नित्या मनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनसूयन्तो मुच्यन्ते ते अपि कर्मभिः
एत्पेतव्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् न चेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्या परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरुति पूरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाम्रियते वह्निः यथादर्शो न मलेन च यतोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणां कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्याद्यौ नियम्य भरतर्षभ पाप्मानं प्रजहीहेन्यं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यं परं मनः मनसस्तु परां बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्थाप्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे हरे कृष्ण हरे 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 राम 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 हरे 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 Yes, Vaishnavi, please unmute. Yes, Mataji. Hare Krishna. अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परंपरा प्राप्तम् इमं राजर्षयो विदुः सकालनेह महता योगो नस्ता परन्तप स एवयं मया तेभ्य योग प्रोक्ता पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ये उत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम् एतद् विजानीयं त्वम् आदौ प्रोक्तवानिति। श्रीभगवानुवाच बाहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्था परन्तप अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वानधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत
अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वितारागा भया क्रोधा मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागतः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् ममावर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्था कर्मणां सिद्धिं यजन्ता इह देवतः क्षिपरं हि मनुष्यलोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणाकर्मा विभागसः तस्या कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मा फले स्पृहः इति मां योऽभिजानाति कर्माभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वातरं कृतं किं कर्म किम् अकर्मेति कवयोऽप्यत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मण्योऽपि बुद्धव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्माणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणं तम् आहुः पण्डितं बुधः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्माण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त्वा सर्वपरिग्रह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यद्रच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समासिद्धावसिद्धौ च कृत्वापि नाभिधायते गतासङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसा यज्ञायाचरता कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महाविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः दैवम् एवापरे यज्ञं योगिना पर्युपासते ब्रह्माग्नवपरे यज्ञं यज्ञेनैवोपजुह्वति श्रुत्रोदीनेन्द्रियाण्यन्ये सम्यग्निषु जुह्वति शब्दादीन् विषयानन्या इन्द्रियाग्निषु जुह्वति सर्वानीन्द्रियकर्माणि प्राणकर्माणि च परे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञश्च यथा यः संशितावृतः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्रणपानागतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहारा प्राणं प्राणेषु जुह्वति
सर्वेप्येते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञशिष्टामृतो भुजो यान्ति ब्रह्मा सनातनम् नायं लोकोऽस्त्य यज्ञस्य कुटोन्या कुरु सत्तत्मा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितं सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यामयाद् यज्ञात् ज्ञानयज्ञात् परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यान्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यस्यसि पाण्डव येन भूत्यानशेषानि द्रक्ष्यस्यात्मन यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानाप्लवेनैव विघ्नां सन्तरिष्यसि यथैदांसि समिद्धोऽग्निर्भस्मासात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मासात् कुरुते तथा नाहि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कलेनात्मानि विन्दति श्रद्धवा लभते ज्ञानं तत्परा संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अग्नश्च श्राद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निमध्नाति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानाशिनात्मनः चित्वैनं संशयं योगम् अतिष्ठोत्तिष्ठ भारतः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण हरे कृष्ण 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 हरे हरे राम हरे राम हरे राम हरे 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 कृष्ण राम राम हरे हरे राम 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 हरे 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 राम कृष्ण हरे कृष्ण राम हरे हरे राम हरे राम कृष्ण हरे कृष्ण हरे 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 राम कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम हरे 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 राम हरे कृष्ण हरे हरे राम हरे राम हरे राम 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 हरे कृष्ण हरे कृष्ण हरे हरे राम हरे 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 राम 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 हरे राम हरे कृष्ण राम हरे राम हरे राम राम हरे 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 राम राम हरे राम Hare Krishna. Chapter 5. Asha, please raise your hand. I am not able to find you. Please raise your hand, Asha. Chapter 5. Otherwise, I have to ask someone else to recite now. Chapter 5. Hare Krishna. Anyone would like to recite chapter 5?
Yes, Pavitra. Hare Krishna. I'm going to unmute you. Are you confident that you can chant chapter 5? Huh? Yes, ma'am. You practiced well, right? Yes. Okay, you can chant. Thank you. Hare Krishna. Hatha Panchamodhyayah Karma Sannyasayogah Arjuna Uvacha Sannyasam Karmanam Krishna Punaryogam cha Shamsasi Echreya Etayorekam Tanme Bruhi Sunishchitam Shri Bhagavan Uvacha Sannyasah Karma Yogascha Nishreyasakaravubhau Tayostu Karma Sannyasat कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलं यत् साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैवश्वपाके च पण्डिताः समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः
छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ एतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। Thank you. हरे कृष्ण। Hare Krishna, Hare Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, हरे Hare हरे Rama, हरे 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 राम हरे राम Hare Hare, Hare Rama, हरे Hare हरे Krishna, कृष्ण Hare हरे Krishna, कृष्ण Krishna Krishna, Hare Hare, Hare Krishna, Rama Krishna, Hare Rama, Hare Hare, Hare Hare Rama, Hare Rama, Hare Hare राम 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 हरे Hare हरे Krishna, Hare हरे Krishna, राम हरे कृष्ण हरे yes, Nirmala Agarwal. Can you please unmute? हरे कृष्ण माता जी। Hare Krishna. अथ षष्ठोऽध्याय श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न सन्न्यस्तसङ्कल्पो योगी भवति काञ्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समाकारणमुच्यते यदा हीनेन्द्रियार्थासु न कर्म संसज्जते सर्वसंकल्प सन्यासी योगारूढस्य दोच्यते उद्रेदात्मानात्मानं नात्मानम् अवसादयेत् आत्मैव यात्मनो बन्धुर् आत्मेव रिपुरात्मनः बन्धुरात्मानस्तस्य येनात्मेवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मेव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयो ज्ञानविज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्म काञ्चन सुहन्मित्रायुदासीन मध्यस्थदेशबन्धुषु साधुष्वपि च पापेषु सम्बुद्धिर्विशिष्यते योगी युञ्जित सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रह शुचो देशो प्रतिष्ठाप्य स्थिर्मानसमात्मनः नात्यक्षिन्तं नातिनीचं चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यच्चित्रेन्द्रियक्रियः उपविश्यासने युज्य योगात्मविशुद्धये समं कायगिरिशोर्गिरिवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं संदिश्चान्वलोकयन् प्रशान्तात्मा विगद्भि ब्रह्मचारी व्रते स्थितः मनः संयमं मच्चित्तो युक्त आसीत् मत्परः युज्यन्नेव सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमा मत्संसाधम् अधिगच्छति नास्त्यस्य योगोऽस्ति न चैकान्तमनुश्रता न चातिस्वप्नशीलस्य जागृतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तमात्मन् येवावतिष्ठते
निष्प्रह सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो नेङ्गते सोपमाश्नता योगिनो यत् चित्तस्य युञ्जन्तो योगमात्मनः। यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्य अत्यन्तिं यत् बुद्धिग्रामतीन्द्रियं वेति यत् न चैवायं स्थिर अचलति तत्त्वतः। यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततम्। यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःख संयोग वियोगं योगि संजितं। स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान कामान् युक्ता सर्वान् शेतसा मनसेवेन्द्रिय ग्रामं विनियम्य समन्ततः शने शनेरुपरमे बुद्ध्या प्रतिगृहीतया आत्मसंस्थमनः कृत्वा न किंचिदपि चिन्तयेत्। यतो यतो निश्चरति मनश्चञ्चलं स्थिरं ततस्थितो नियम्येतात्म अन्येवं वशं नयेत्। प्रशान्त मनसं येनं योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतं कल्मषम्। युज्यन्नेवं तदात्मानं योगी विगत कल्मषः सुखेन ब्रह्म संस्पर्श अत्यन्तं सुखमश्नुते। सर्वभूतिस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मोपयमेन सर्वत्र समं पश्यति योजुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलवस्थाति स्थितं स्थिराम्। चञ्चलं हि मनः कृष्ण प्रमाथि बलभद्रम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनोदुनिग्रहबलम् अभ्यासेन तु कौन्तेय वैराग्येण च गुह्यते। असंयतात्मना योगो दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता शक्यो माप्तुमपायतः। श्री अर्जुन उवाच अयति श्रद्धयोपेतो योगच्चलितमानसः अप्राप्य योग संसिद्धिं काम गति कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्ट क्षुण्णा भ्रम विनश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणपति। एतन्मे संशयं कृष्ण छेतुमहर्षशेषतः तदन्यः संशयस्यास्य छेत्तानादुपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकानुषित्वा शाश्वती समाः शुचिनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम्। एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम्। यतते च ततो भूय संसितो कुरुनन्दन पूर्वाभ्यासेन तेनैव यते यावशोऽपि च सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। प्रयत्नात्मनस्तु योगी संशुद्धि किल्बिष अनेक जन्म संसिद्ध ततो याति परां गति। तपस्वी योधिको योगी ज्ञानेभ्योऽपि मतोऽधिक कर्मेभ्यो चाधिको योगी
तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भक्तेयो मां समे युक्ततमो मतः। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषद ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्याय। श्री कृष्णार्पणमस्तु। हरे हरे कृष्ण हरे कृष्ण हरे कृष्णा हरे हरे कृष्ण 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 हरे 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 राम राम हरे राम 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 हरे हरे कृष्ण हरे हरे कृष्ण हरे हरे राम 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 Hare Krishna. Yes, Karthikeyan Prabhuji, please unmute. अथ सप्तमोऽध्यायः श्रीभगवानुवाच मय्या शक्तमनः पार्थ योगं युञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं च विज्ञानम् इदं वक्ष्यामि यशेषतः यज्ञात्वा नेह भूयो अन्यत् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यदति सिद्धये यदधामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कारमिदीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमिदस्पन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं तार्तये जगत् एतत् योनीनि भूतानि सर्वाणि इति उपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसो अहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्मावृत्तो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एव तितान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमये भावैरेपि सर्वमिदं जगत् मोहितं नाभिजानाति मामेव्य परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया अपहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्तार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानितो अत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी त्वात्वैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मासु दुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते अन्यदेवताः तं तं नियममास्ताय
प्रकृत्या नियता स्वया यो यो यां धनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विददाम्यहम् सदया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमाभन्नं मन्यन्ते माम् अबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं सा समधीतानि वर्धमानानि सार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वगतं पापं ज्ञानानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यदन्ति ये ते ब्रह्मदद्विदुः कृत्स्न मध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम हरे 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 कृष्ण हरे कृष्ण हरे हरे कृष्ण राम हरे हरे राम हरे राम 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 हरे हरे राम राम हरे राम हरे Sunila Desai, please unmute. Sunila Desai, chapter 8, please unmute. You have to unmute, yes. Yes. Hello, ma'am. Sunila Desai, I am. Yes, you can start. Yeah, I can start. Okay, thank you. Arjuna Vacha Kim Tad Brahma Kimadhyatmang Kim Karma Purushottama Adibhutascha Kim Prokta Madhidevam Kimuchate Adhiyatnya Kathang Kotra Dehe Asmin Madhusudana Prayanakale Chakathai नेयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्म परमो स्वभाव्योऽध्यात्ममोच्यते भूतभावोद्भवकरो विसर्गकर्मसंहित अधिभूतं चरो भाव पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति मद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनोर्बुद्धिर्मामैवैष्यस्य संशयः अभ्यासयोगयुक्तेन
चेतसा न्यान्यगामिनां परमं पुरुषं दिव्यै याति पार्थानुचिन्तयत कविं पुराणं मनुषासितारं मनोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूप मादित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपोति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यत्यो वितरागाः यदिच्छन्तो ब्रह्मचर्ये चरन्ति तत्ते पदौ संग्रहेण प्रवश्ये सर्वद्वाराणि संयम्य मनोहृदि निरुद्ध च मूर्ध्याध्यायात् मनः प्राण मास्तितो योगधारणाम् ॐ इत्येकाक्षरं ब्रह्म व्याहरन् मां मनुस्मरन् यः प्रयाति त्यजन् देहौ स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमा शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भुवनान् लोकाः पुनरावर्तितोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्त महर्यद् ब्राह्मणो विदुः रात्रियुगसहस्रान्तान् ते होरात्रविदो जनाः अव्यक्तादव्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तुं तातु भावोऽन्यो व्यक्तो व्यक्ता सनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहु परमां गति यं प्राप्यं निवर्तन्ते तद्धाम परमं मम पुरुषस्य परपार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्ति मावृत्ति चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभम् अग्निर्ज्योतिर्सह शुक्लस्य षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमासं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यात्यन्यवृत्ति मन्यया वर्तते पुनः नैते श्रुति पार्थ जानन न योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपसु चैव दानेषु यत्पण्यफलं प्रदिष्टम् अत्तेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्
इति श्री महाभारते सतशास्त्राणां शिष्टायां वैद्या ब्रह्म भागवत विद्या ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अष्टमोऽध्यायः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे कृष्ण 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 हरे कृष्ण हरे कृष्ण हरे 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 राम राम हरे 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 राम राम हरे हरे कृष्ण हरे हरे, हरे राम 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 हरे हरे। कृष्ण हरे राम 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 हरे कृष्ण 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 हरे हरे राम राम Yes, Monica Patel, please unmute. Hare Krishna. Am I audible, Mataji? Yes, yes. Om Atmane Namaha. Atha Navamoധ്യായः. Your audio, Hare Krishna, your background noise is there. Please take care of your background noise. And your audio is not clear. Please take care. Atha Navamoധ്യായः. Is it okay now? Yes. Okay. Shri Bhagavan इदन्तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धदानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाश स्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुरानेन कौन्तेय जगद्विपरिवर्तये अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परमभावमजानन्तो मम भूतमहेश्वरं मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञस्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं पिताहमस्य जगतो माता धाता पितामहः वैद्यं पवित्रमोङ्कार रुक्सामरजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासस्य शरणं सुहृत् प्रभावः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षन् निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुनः त्रैविद्या मां सोमपाः पूतपापा
यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः ते अपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च्यवन्ति ते यान्ति व्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेजा यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि यददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्तेय प्रीतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य ये अपि शुभ्रपापयोनयः स्त्रियो वैश्यास्तथा शूद्राः ते अपि यान्ति परां गतिं किं पुनर्ब्रह्मणाः पुण्या भक्ता राजर्षयस्तथा अनित्यं सुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम हरे हरे कृष्ण कृष्ण हरे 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 कृष्ण हरे राम हरे राम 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 हरे राम राम हरे राम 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 हरे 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 राम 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 Yes, Mani Singh, please unmute. हरे कृष्णा। ओम परमात्मने नमः। दशमोऽध्यायः विभूति योगः। श्रीकृष्ण उवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो माम् अजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमः शमः
सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मानवस्तथा मद्भवा मानसा जाता येषां लोक इमः प्रजाः एतां विभूतियोगं च मम यो वेत्ति च त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा स्वभावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषावेनुकं पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव विवृषि मे सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देवान् दानवः स्वयमेवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वाक्तुमर्हसशेषेण दिव्याह्यात्मविभूतयः यार्विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठति कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथं तुप्तहि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्ति ते कथयिष्यामि दिव्याह्यात्मी विभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः अहम् आदिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषारविरंशुमान् मरीचिर्मतु ऋतम् अस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि वेदानास्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्कराश्चास्मि वित्तोषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहम् पुरोधसां च मोक्षं मा विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसास्मि सागरः महर्षीणां भृगुरहं गिरम् अहस्म्यमक्षरम् यज्ञानां जपयोग्यस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः
गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं व्रजं धेनूनामस्मि कामधुक् प्रजनाश्चस्मि कन्दर्पः सर्पणामस्मि वासुकिः अनन्ताश्चस्मि नागानां वरुणो यादसामहं पितॄणाम् अज्यमस्मामि चास्मि यमः संयतामहम् प्रह्लादस्मि वैदैत्यानां कालः कलयतामहं मृगाणां च मृगन्ध्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामशास्त्रभूतामहं झषाणां मकरश्चास्मि श्रोतसाम् अस्मि जाह्नवी सर्गाणाम् आदिरन्तश्च मध्यं चैवहम् अर्जुन अध्यात्मविद्याविद्यानां वादः प्रवदतामहम् अक्षराणामरोऽस्मि द्वन्द्वसमासिकश्च स अहं वक्ष्यामि अक्षय धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीवाक् च नारीणां स्मृतिमेधा धृतिः क्षमा बृहत्सामतसाम्नां गायत्री छन्दसामहम् वासनां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्युतं छलयतस्मस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अप्यहं व्यासः कवीनामुषिना कविः दण्डो दमयतास्मि अस्मि नीतिरस्मि जगीषताम् मौनं चेवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुनं न तदस्ति विना यत् स्यान् मया भूतं चराचरम् नानोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष चतुद्देशतः प्रक्तो विभूतिर्विस्तरो मया यद्यद्विभूतिमत्स्वत्वं श्रीमद्जुर्जितमेव वा तत्तत् एव आगच्छत्वं मम तेजोम् असम्भवम् अथवा बहुनैतेन किं ज्ञातेन तव अर्जुन विष्टोभ्यामहितं कृष्णम् एकांशेन स्थितो जगत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोग नाम दशमोऽध्यायः। हरे कृष्ण। Hare Krishna. You should never say that Shri Krishna Uvacha. It should be Shri Bhagavan Uvacha. I don't know from where did you get this Shri Krishna Uvacha. You started with Shri Krishna Uvacha. We don't say like that. We should say Shri Bhagavan Uvacha. Bhagavan Uvacha. Thank you, Mataji. Hare Krishna, Hare Krishna, Hare Krishna, Krishna, Hare Krishna, Hare Krishna Hare Rama, Hare Rama, Hare Krishna Rama, Hare Krishna Hare Rama, Rama Rama, Rama Rama, Hare Rama, Rama Rama, Hare Rama, Rama Rama, Hare Hare, Krishna Krishna, Hare Hare, Hare Krishna, Hare Rama. Hare Krishna. Krishna Veni. Yes. हरे कृष्णा। Hare Krishna. ओम श्री परमात्मने नमः। अत एकादशोऽध्यायः।
विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंस्थितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। एवमेतद्यथार्थ त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि चतुष्षोत्तरसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यास्यानि भारत। इहैकस्तं दहत् कृष्णं पश्याद्य सचराचरम् मम देहे गुडाकेश पचान्यद् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टो पृष्ठरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थम् विशेषं सर्वानुरङ्गान् सदिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रिनं च तेजोराशिं सर्वतो दीप्तमन्तम् पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निदानं त्वमव्यय शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीपहुताहुषक्पत्रम् स्वतेजसा विश्वमिदं तपन्तम् द्यावपृथिव्योरिदमन्तरं हि व्याप्तं चैक्येन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यदतिं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति
केचित् भीता प्राञ्चलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुन्वन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतचोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुदंष्ट्रां करालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं न विष्णो दंष्ट्राकरालानि च ते मुखानि द्रश्चैव कालनलौ सन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवे स जगन्निवास अमी च त्वां धृतराष्ट्रपुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाना विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्लग्ना दशनान्तरेषु तं दृश्यन्ते चूर्णैस्तैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रवेमाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं जलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमानसमन्तात् लोकान् समग्रान् वदनैज्वलन्भिः तेजोभिरापूर्य जगत् समग्रं वासस्तवे उग्रा प्रतपन्ति विष्णो आख्याहि मे को भवानुग्रहरूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः कृतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यतिष्ठा युध्यस्वजेतासि रणे सपत्नान् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमान किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नमरेन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं सत् त्वमादिदेव पुरुषः पुराणः त्वमस्य विश्वस्य परं निदानं वेत्तासि वेद्य च परं च धाम
त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निवरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमोऽस्तेऽस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः प्रस्तादतः पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासात्तमसत्कृतोऽसि विहारशय्यासन भोजनेषु एको तवाप्यच्युत तत्समक्षं तच्छामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् त्वत्समोऽस्य यद्यदिक्कृतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहं मीशमीड्यम् पितेव पुत्रस्य सखेव सख्युः प्रियप्रियार्याहसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशक्यम् अहं निर्लोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमेदम् व्यपेत प्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुन वासुदेवस्तदोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन च चेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म मत्परमः मद्भक्तसङ्गवर्जितः निर्वैर सर्वभूतेषु यशस मामेति पाण्डव। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम एकोदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम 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 हरे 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 राम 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 हरे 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 राम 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 हरे हरे कृष्ण कृष्ण Srila, please unmute.
Srila, please unmute. Yes. Yes. ओम श्री परमात्मने नमः। श्रीमद्भगवद गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ताये भक्तस्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगी वित्तमाः। श्री भगवानुवाच मय्यावेश्य मनो इमान् नित्ययुक्त उपासते श्रद्धया परयोपेताश् ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वचिन्तं च कूटस्थमचलं ध्रुवं सन्न्यमिन्द्रियग्रमं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूते हिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहि वद्विरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्यु संसार सागरात् भवामि न चिरात् पार्थ मय्यावेश्यत चेतसाम्। मय्येवैमन आधत्स्व मयि बुद्धिं निवेशय निवेशस्सि मय्येव अथ ऊर्ध्वं न संशयः। अतः चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छप्तुं धनञ्जय। अभ्यासेऽपि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोषि कर्तुं मद्योगमश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानाभ्यासाज् ज्ञानध्यानं विशेष्यते ध्यानात् कर्मफलत्यागस्त्यागच्छन्तरनिरम्। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मयर्पित मनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मन्नो दिजते लोको लोकत्रोदिजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो ये स च मे प्रियः। अनेपेक्षा शुचिर्दक्ष उदासीनो गतो बिथा सर्वरंभ परित्यागी यो मद्भक्तः स मे प्रियः। यो न रुष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समाशत्रु च मित्रे च तथा मानोपमानयोः शीतोष्णु सुख दुःखेषु समसंगविवर्जितः। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टयो न केनचित् अनेकेत स्थितमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धा दानमत्परमा भक्तिस्तेतीव मे प्रियः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे राम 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 Yes, Chitra Murthy, please unmute. Yes, ma'am. I am ready. Yeah, please start. Shall I read?
Yes, yes. अध्यायं 13 श्री भगवान् उवाच इदं शरीरं कौन्तेय क्षेत्रमिति यते एतत् यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तत्वितः क्षेत्रज्ञं चाभिमं वित्ति सर्वे क्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तत् ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतच्छयत् सचयो यत् प्रवाच्य तत् समासेन मे शृणु ऋषिभिर्बहुधा गीतं शब्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव ये तु मद्भिर्विनिश्रितैः महाभूतान् महाङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि तस्यज्ञ पञ्चेन्द्रियकोसराः इच्छा च द्वेष सुखं दुःखं संघातचेतनाकृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमतं पित्व महिंसा शान्तिरार्चवम् आचार्योपासनं सौसं तत्रैयमात्य विनिग्रहः इन्द्रियार्थेषु वैराग्य मनङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् अशन्ति रणविश्वङ्ग पुत्र तारगृहादिषु नित्यञ्च समसित्व निष्ठानिष्ठोपपत्तिषु मयि सान्यं योगेन भक्तिरव्यभिसारिणी विविक्तेशसेवित्व मरदीर्जनसंसति अध्यात्मज्ञान नित्यत्वं त्वज्ज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्त मज्ञानं पततो ज्ञता ज्ञानं यत्तत् प्रपश्यामि यज्ञात्वं मृदस्मश्नुते अनादिमः परब्रह्म न सतन् नासु तुष्यते सर्वतः पानिपातां तत्सर्वदोषि तिरोमुखं सर्वतः स्मृतिमल्लोके सर्वमावृत दृश्यते सर्वेन्द्रियगुणापासं सर्वेन्द्रियविवर्जितम् अशक्तं सर्ववृत्सैव निर्गुणं गुणभोक्तृ बहिरन्तच्च भूतानां मरजस्तरमेव च सूक्ष्मत्वात् तत् विज्ञेयं दूरस्तज्ञ शान्तिके सत् अविभक्तच्च भूतेषु विभक्त निवसतितं भूतपृथक् ज्ञेयं कृष्णुं प्रभविष्णु च ज्योतिर्षमापि तज्ज्योतिस्तमसः परमुष्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयच्छोक्तम् 13:20. Yes. Mataji, 13:20. Hare Krishna. No, she is not moving properly. Now you be here. Yes, 13:20. Yes, சொல்லுங்க. Yes. Continue. Hello? Please continue. So 20 shall I continue? From 20 you continue. Okay. 13:20. कार्य कारण कर्तृत्वे हेतु प्रकृतिरुष्यते पुरुषस्तु दुःखाना भोक्तृत्वे हेतुरुष्यते पुरुष प्रकृतिसत्तो हि पुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसंज्ञस्य सतसत्योनिजन्मसु उपतृष्टानुमन्ता च पाता भोक्ता महेश्वरः परमाद्धिसायुक्तो देहमिस्मिन् पुरुष परः य एवं वेति पुरुषं प्रकृतिं सकृणे सः सर्वथा वर्तमानोऽपि अभिनस भूयो अभिजायते सत्याने नात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सागत्येन योगेन
कर्मयोगेन सापरे अनयेत्तवेव मजानन्त श्रुत्वान्येभ्य उपासते ते अपि साधितरस्येव मृत्युं शृणिपरायणाः यावन् यज्ञायते किञ्चित् सत्त्वं सत्तावरं जङ्गमं क्षेत्रक्षेत्रज्ञसंयोग तद्वित्ति परतर्षभ समं सर्वेषु भूतेषु निष्ठन्तं परमेश्वरं विनिशयन् सव विज्ञन्तं य पश्यति स पश्यति समं पश्यन्ति सर्वत्र समयस्सन्ति तमीश्वरं न हि सन् यात्मानं तथा याति पराङ्गतिं पराकृत्यैव स कर्माणि क्रियमाणानि सर्वशः य पश्यन्ति तदात्मान मत्कारं स पश्यति यथा भूतपृथक्भाव मेघः सत्यमनुपश्यति तत एव च विस्तारं ब्रह्म संपयतो तथा अनादित्वा निर्गुणात्मा परमात्मायामव्यया शरीर सत्तोऽपि कौन्तेय न करोति न लिभ्यते यथा सर्वगतं सौष्म्या सकाशं नोपलिवस्थितो निदेहे आत्मात्मानोपलिप्यते यथा प्रकाशयन् योगे कृत्सनं लोकमिं रविः क्षेत्रं क्षेत्री तथा कृत्सनं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेव मन्दरं ज्ञान सुषा भूतप्रकृतिमोक्षं स ये विदुं यान्ति ते परम् इति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञ विभागयोगे नाम त्रयोदशोऽध्यायः। हरे कृष्ण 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम हरे राम राम हरे राम कृष्ण हरे कृष्ण हरे राम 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 हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे yes Shankar Prabhuji you can start. हरे कृष्णा माताजी am I audible? Yes अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमतो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथिन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिः अहं बीजप्रदः पिता। सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद् विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्माणामशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतवर्षभ।
अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्थाः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यथा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैलिग्यैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव नाद्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखः स्वस्थः समलोष्माश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्यवस्य च शाश्वतस्य च धर्मस्य सुखसैक्यांतिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण कृष्ण हरे हरे राम। Yes, Rekha Nagesh, please unmute. Can I start, Mataji? Hare Krishna. Hare Krishna. पुरुषोत्तम योगः श्री भगवानुवाच ऊर्ध्वं मूलम् अधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृता सस्य शाखा गुणा प्रवृद्धा विषया प्रबालः अधश्च मूलम् ननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठः अश्वत्थमेनं सुविरूढमूलं सङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवृत्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्तिः प्रसृता पुराणिः निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञे
चच्छन्तमूढा पदमव्ययं तत् न तत्पसयते सूर्यो न सशङ्का न पावका यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूत सनातना मनुष्यष्टान्द्रि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्च पुत्रमतीश्वर गृहीतैतानि संयाति वायुर्गन्धनिवाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानां वा गुणान्वितं विमूढनानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिन शयनां पश्यन्तनवस्थितं यतन्तोष्टकृतात्मानो नैनं पश्यन्त चेतसा यदादित्यगतं तेजो जगद्भासमतेऽखिलं यश्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वा सोमो भूत्वा रसात्मका अहं वैश्यनरो भूत्वा प्राणिनां देहमाश्रिता प्राणपानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तां स्मृतिर्ज्ञानमपोहनं च वेद्यैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेव विदेव चाहम् द्वाविमौ पुरुषौ लोके क्षराक्षर एव च क्षर सर्वाणि भूतानि कूटोऽस्थोऽक्षर उच्यते उत्तमं पुरुषस्त्वन्या परमात्मेत्युदाहृता यो लोकोत्रयमाविश्य बिभर्तव्यय ईश्वरा यस्माक्षरमतीतोऽहम् अक्षरदापि चोत्तमा अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमा यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वा भावेन भारत इति गुह्यं तः शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमांश्च कृत्कृत्यश्च भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। हरे कृष्ण। कृष्ण हरे कृष्ण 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 हरे हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण राम कृष्ण राम हरे हरे राम राम हरे हरे राम हरे हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे राम राम हरे राम हरे। हरे हरे। Chapter 15, Lakshmi Shankar. Lakshmi Shankar, are you there? Meera Puneet, can you please unmute and start chapter 7? Chapter 16. Chapter 16. Hello.
मेरा पुनीत Hello. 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 ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ ಹೇಳಿ. ನಮ್ದು 17ನೇ ಅಧ್ಯಾಯ ಮಾತಾಜಿ. Chapter 16. Mine is chapter 17th, Prabhuji. ಇವರು ಚಾಪ್ಟರ್ 16. One second. Chapter 16. Okay. Nivedita. Okay. Nivedita Mataji. 1 second. Nivedita Soneji. You didn't mention chapter name against your name. Can you please unmute Nivedita Mataji? Nivedita, yes. Please, I'm sending you a unmute request, Mataji. Please check. Okay. Hare Krishna Prabhuji, I am not allotted any chapters. I am saying Nikita Mataji is given chapter 16. Nikita Mataji. I am not allotted any chapters. Okay. You can see in the participant Okay, list, yes. Nikita Mataji. That's why. Yes. Nikita. Yeah, Nikita Mataji, please unmute. Okay. Hare Krishna. She can carry it. Nikita Mataji, please start. Nikita Mataji, your audio is not there. Can you please unmute Nikita Mataji? Nikita Mataji is not unmuting. Any challenges? Hare Krishna Prabhuji, Lakshmi Shankar, she will recite. Please find out Lakshmi Shankar. My connection lost, sorry. There is a Lakshmi Shankar, she will recite 16th chapter. Okay. Because I am no host, because now I lost my connection. I'm just looking for Lakshmi. What is the spelling? Lakshmi Govindappa. Yes, now Supriya, you are a host. Please make me co-host, Supriya. Lakshmi Shankar is not there. There is only Lakshmi is there. I'm not sure. Yes, please unmute her. Maybe she is the one. Lakshmi Mataji, can you please unmute? Lakshmi Mataji. Shubham Das. Let's wait, Shubham's Prabhuji. He will chant? He says he will chant. Shubham Das. Can we unmute him? Because... Yes. Okay, Shubham Prabhuji. I'm just asking you to unmute. Can you please unmute and start? Prabhu, please unmute. Hare Krishna Prabhuji. Hare Krishna. Can you please start? षोडशो अध्याय ऋषि भगवान उवाच संशुद्धिर्ज्ञान योग व्यवस्थिति दानं तमस्य यज्ञस्य स्वाध्यायस्तार्जवम् अहिंसा सत्यं क्रोधस्त्याग शान्तिरपैशुनं दया भूतेष्वलोलुप्तं मार्दवं रीरचापलम् तेजक्षमा धृति शौचं द्रोहं नातिमानिता भवन्तीं सम्पदं दैवीम् अभिजातस्य भारतः दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं च अभिजातस्य पार्थं सम्पदमासुरीम्.
Devim Hare Krishna, your Sampadam voice is not clear. Can you please chant louder? Should be louder and clear. Devim Sampadvimokshaya Nibandhaya Surimata Mashucha Sampadam Devim Abhijatosi Pandavaha Do Bhut Swargalokesmin Dev Asura Evacha Devo Vistarasha Pauktam Asurang Parthame Shrinu Pravriting cha nivriting cha janana vidurasura na shauchang na api chacharo na sattvam teshu vidyate aswatyam pratishthang te jagadahu nireshwaram aparasparam sambhutam kimanyat kamuhetukam etang drishtimavashtabhyam नष्टात्मानोऽल्पबुद्ध्यय प्रभवत्युग्रं कर्माणः क्षयाय जगतो हिताः कामानमाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहन् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयं च प्रलयान्तमुपाश्रिताः कामोपभोगं परमा एतावदिति निश्चिता आशापशाशतेर्वधा कामक्रोधपरायणः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धमम् असौ मया हतः शत्रुर्हनिष्ये च परानपि ईश्वरोऽहमहं भोगिं सिद्धोऽहं बलवान् सुखी आढ्योऽभिजानवामहंसि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्ता विभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विता यजन्ते नाम यज्ञस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोध च संश्रिताः मामात्मपदेहेषु प्रद्विषन्तो अभ्यसूयका तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिप्राम्य च श्रमशुभा न आसुरी श्वेव योनिषु आसुरीं योनिमापन्या मूढा जन्मनि माम प्राप्येव कौन्तेय ततो यान्त्यधमागतिम् त्रिविधं नरकस्येदं द्वारं नाशनम् आत्मनः कामः क्रोधस्तथा लोभस्तस्मादेत्यत्र त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारे त्रिभिर्नर आचरत्यात्मश्रेयस्ततो यान्ति परां गतिम् स यः शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितो यत्त्वं शास्त्रविधानोक्तं कर्म कर्तुमि Om Tat Sat iti Srimad Bhagavad Gitaatsu Upanishadsu Brahma Vidyayam Yoga Shastre Shri Krishna Arjuna Samvade Daivasura Sampad Vibhaga Yogo Nama Shodashodhyayaha Hare Krishna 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 Hare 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 Rama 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 Hare Hare Krishna Krishna Hare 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 Rama Rama Hare Hare Yes, Meera Puneet. Please unmute. Hare Krishna Mataji. Hare Krishna.
ॐ नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विता तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसा प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ता कामरागबलान्विता कर्षयन्त शरीरस्थं भूतग्राममचेतसः मां चैवान्त शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहार सात्विका प्रियाः। कट्वं ललवणात्युष्णा तीक्ष्णरूक्षविदाहिनः आहार राजसस्येष्टा दुःखशोकमयप्रदाः। यातयामं गतारसं पूतिपर्युषितं च यत् उच्छिष्ट्वामपि चामेध्यं भोजनं तामसप्रियम्। आफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यवेति मनः समाधाय स सात्विकः। अभिसन्धायतु फलं दम्भाताम् अपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। विधिहीनम् असृष्टान्नं मन्त्रहीनम् अदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विज गुरुप्रज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यम् अहिंसा च शारीरं तपवुच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियं हितं च यत् स्वाध्यायाभ्यसनं चैव वाग्नयं तपवुच्यते। मनःप्रसाद सौमत्वं मौनमात्मा विनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरै अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत्
क्रियते तदिह प्रोक्तम् राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सानार्थं वा तत्तमसमुदाहृतम् दातव्यम् इति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति तस्मादोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यानभिसन्धाय फलं यज्ञतपक्रियः दानक्रियाश्च अविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दात् पार्थयुज्यते यज्ञे तपसि दाने च स्थिति सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेप्य नो इह ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे राम हरे राम हरे कृष्ण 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 हरे राम हरे Yes, Shrikala, please unmute. Hare Krishna. Hare Krishna. Hare Krishna. Please start. Om Namo Bhagavate Vasudevaya. Moksha Sannyasa Yogo Nama Ashtadashodhyayah. Arjuna Uvacha Sannyasasya Mahabaho Tattvamichhami Vedidum Tyagasya cha Rishikesha Rudrakeshi Nishudana Sri Bhagavan Uvacha Kamyanam Karmananyasam Sannyasam Kavayo Viduhu Sarva Karma Phalatyagam Prahustyagam Vijakshanaha Tyajyam Doshavajityeke Karma Prahur Manishinaha Yajnadanapakarma Natyajamidhi Chapare Nischayam Shruname Tatra Tyage Bharada Sattama Tyago Hi Purusha Vyakra Trivitha Samprakirtidaha
यज्ञदान तपकर्म न त्याजं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यवः कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात्यस्य परित्यागः तामसस्य परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेश भयात्यजेत् तकृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव तत्याग स्वात्विको मदः न कुशलं कर्म कुशलेनानुषज्यते त्यागी स्वतः मेषदः यस्तु कर्मफलत्यागी सत्यागीत्यधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैदानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः ज्ञानं वा विपरीतं वा पञ्चैते सन्ध्य तस्य हेतवः तत्रैवं सदि कर्तारम् आत्मानं केवलं तु यः पश्यत् बुद्धित्वात् सपश्यति दुर्मतिः यस्य नाहं कृतो भावः न लिप्यते हत्वापि स इमां लोकानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविध कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि स्वात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृत्सनवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं संगरहितं अरागद्वेषदकृतम् अफलप्रेप्सुना कर्म यत्तस्त्वात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसा अनपेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोऽनहं वादी चित्सुमुत्साहसमन्वितः सिद्ध्यसिद्धोर्निर्विकार कर्ता स्वात्विकमुच्यते रागी कर्मफलप्रेप्सु लुब्धो हिंसात्मको शुचिः हर्षशोगान्वितकर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतं स्तब्ध चढो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं हृदेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनं जया प्रवृत्तिं च निवृत्तिं च कार्यकार्ये भयाभये
बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ स्वात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांशु बुद्धि सा पार्थ तामसी धृत्यायया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् सुधाधारयेदर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं तिद्वाने त्रिसाद्रमदे यत्विदुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृदोमपमम् उपमम् तत्सुखं स्वात्विकं प्रोक्तात्मबुद्धिप्रसादजं विषयेन्द्रिय संयोगात् अत्यदोमृदोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतम् यदग्रे चानुबद्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम् हरे कृष्ण हरे कृष्ण हरे कृष्ण Hare Krishna Mohini, please unmute. Hare Krishna Mataji. You can start. Continue Mataji. Yes. न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणः क्षत्रियः वैश्यां शूद्राणां च परन्तपा कर्माणि प्रविभक्तानि स्वभावपरभवैर्गुणाः शमोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानमविज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजोधृतिर्दाक्ष्यं युद्धे चाप्ये पलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषि गौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वस्वे कर्मण्यभिरता संसिद्धिं लभते नरः स्वकर्मनिरता सिद्धिं यथा विन्दति तच्छृणु यथा प्रवृत्ति भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवा श्रेयाना स्वधर्मो विगुणा परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वानाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृता असक्त बुद्धि सर्वत्र जितात्मा विगता स्पृहा नैष्कर्म्य सिद्धिं परां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धया विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो वियुज्य च विविक्तसेवी लघ्वाशी यत्वा काये मानसा ध्यानयोग परो नित्यं वैराग्यं समुपाश्रिता अहंकारं बलं दर्पं
कामं क्रोधं परिग्रहं विमुच्य निर्मम शान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूता प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। भक्तया ममभिजानाति यावन्यश्चास्मि तत्त्वता ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यापाश्रया मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परा बुद्धियोगमपुपाश्रित्य मच्चित्ता सततं भव। मच्चित्ता सर्वदुर्गाणि मत्प्रसादतरिष्यसि अथ च त्वेव अहङ्कारान् शोषयसि विनक्ष्यसि। यदहङ्कारमाश्रित्य नायोत्स्य इति मन्यसे मिथ्येष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति। स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यसि वशोऽपि तथा। ईश्वरः सर्वभूतानां हृदयेऽर्जुन तिष्ठति भ्रामयान् सर्वभूतानि यन्त्ररूढानि मायया। तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृश्यत दशेषेण यथेच्छसि तथा कुरु। सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रेयोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां योऽभिसूयति। य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यसि भक्तिं मयि परां कृत्वा मामे वैश्यत संशया। न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमा भविता न मे तस्माद् अन्यप्रियतरो भुवि। अध्येष्यति च मे इमं धर्मयं संवादाव्ययो ज्ञानयज्ञेन तेहानम् इष्टस्यामिति मे मति। श्रद्धावान् अनुसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभालोकान् प्राप्नुयात् पुण्यकर्मणाम्। कच्चिदेतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिद् ज्ञानं सम्मोहा प्रणष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। संजय उवाच इत्याहं वासुदेवस्य पार्थस्य च महात्मना संवादम् इमं श्रोषम् अद्भुतं रोमहर्षणम्। व्यासप्रसादात् श्रुतवाने एतद् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं। राजन् संस्मृत्य संवादम् इममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः। तत्संस्मृत्य रूपम् अति अद्भुतं हरे
विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरो कृष्ण यत्र पार्थो धनुर्धरा तत्र श्रीर्विजयभूतिर्ध्रुवा नीतिर्मतिर्मम ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे मोक्षसंन्यासयोगो नामः अष्टादशोऽध्यायः। हरे हरे कृष्णा कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम हरे राम राम हरे राम राम हरे राम हरे हरे राम हरे राम हरे राम हरे राम राम हरे हरे राम हरे राम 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 हरे हरे श्रीमद् भगवद गीता ग्रंथराज की जय। श्रील प्रभुपाद की जय। श्रील गुरुदेव की जय। अनंत कोटि वैष्णव वृंद की जय। हरे कृष्ण प्रभु जी। थैंक यू। हरे कृष्ण प्रभु जी। Hare Krishna Mataji. Hare Krishna. This is me. Yes. Thank you, Mataji. Thanks a lot. So every Hare day, Krishna Prabhu ji. every Ekadashi, so consistently, every Ekadashi you do this Gita chanting. Thank you, Mataji. Thanks a lot. Thank you so much Prabhu ji. Hare Krishna. Hare Krishna. So I thank you all, everyone, all the devotees who have gathered today for this Gita chanting on behalf of Shri Shri Radha Govinda Temple. So thank you so much for chanting the Holy Gita. So every Ekadashi, we have been doing this tapasya, 3 hours from 10 o'clock till 1 o'clock. We are all chanting so nicely. And personally, Shobhamai Mataji is to be given the credit. Every Ekadashi organizes this event. And she herself does a lot of austerities on Ekadashi. So thank you, everybody. So this way we encourage each other, we inspire each other, so that to alone chant, it is difficult. To alone, if you are to be asked, let me chant the whole Gita, our mind is so much distracted, so many things. But together, we are all together. So everybody is inspired, encouraged to chant, to remember the Lord, remember his Holy Gita. So Krishna has given us this Holy Gita. So just to remember the Gita Mahatmya, the 5th one, I was just trying to, just a minute. Yeah, I think everybody can see this. The 4th Gita Mahatmya says, Gita Sugita Kartavya, Kimanye Shastra Vistaraihi, Yasvayam Padmanabhasya Mukha Padmad Vinisrata. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. So it is saying, Shankaracharya, the great Acharya, is saying, because it is spoken directly by the lotus mouth, it's coming from the lotus mouth of Krishna, so there is no need for any other Vedic literature. Vedeshya sarve rahameva vedyaha. One need only attentively and regularly hear and read Bhagavad Gita. So it's only that we increase our attention, we increase our consistency in reading, understanding the message of the Lord. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. So it is definitely not possible. We are not so educated. We have not learned the Sanskrit language. Like previously, they used to go to Gurukula and start this understanding, study. Their whole lifetime was for that. But this is not necessary. This is not necessary. This one book, Bhagavad Gita, will suffice because it is spoken by the Supreme Personality of Godhead. Okay, very different. Yeah. Yes. Thank you, everybody. So this way, it's a holy day, Ekadashi, very holy day, where we do our more and more devotional activities. Mainly, that is the day for that, kept aside for that. So this way, by chanting, by reading, and chanting this Bhagavad Gita, 2.5, 3 hours, we are doing this. So this way, we kept our time to focus ourselves on the Lord by remembering His holy
words, the Bhagavad Gita. So many devotees, they even chant 64 rounds this way. So many ways people, but this is a very nice way wherein we can focus ourselves, to put our mind on the Lord, so that we please the Lord. The activity to please the Lord we do on this holy day, Ekadashi day. So thank you, everybody. Thank you so much. Hare Krishna, dear devotees. Thank you so much for joining with us for this recitation program. All the reciters recited well. So thanks so much. So any devotional service or activities we perform on Ekadashi day would give immense benefits. So Ekadashi is very auspicious day for charity too. As all of you know that the ISKCON Mangalore is going to start the construction of temple shortly. You can donate according to your capacity. So many sevas are there. One brick to the temple in your name. So it would cost only 1,500 rupees. So those who wish to donate can leave your number in the chat box or can message me. I'll send you the donation links. So you can donate according to your capacity. Hare Krishna Prabhuji, if possible, can you please share the donation link in chat box? Okay, it's there, Mataji, here. Mataji, I have made you the host. Otherwise, you have the facility there, Mataji? Links, yes, Prabhuji. I'll try to. I made you the host, Mataji, now. Yes, Prabhuji. Yes. Thanks. Hare Krishna, dear devotees. If anyone, those who wish to donate, can leave your message in the chat box. I will send you the donation links. Hare Krishna. Thank you so much. Hare Krishna. I have sent links also for the donation. Also, some people have given the number. I'll note down the numbers and I'll send you the donation links. Also, I have given my number here. You can contact me. Hare Krishna. Thank you so much. Hare Krishna. Yes, Prabhuji. Yes, Mona Parashar Prabhuji. I'll send you the bank details. Thank you, Prabhuji. You can also message me. I have sent my number here. ಭೂಲಕ್ಷ್ಮಿ ಅವರೇ ನೀವು ನನ್ನನ್ನು ಕಾಂಟ್ಯಾಕ್ಟ್ ಮಾಡಿ, ಓಕೆನಾ? ನಿಮ್ಮ ಹತ್ರ ನನ್ನ ನಂಬರ್ ಇದೆ ಅಲ್ವಾ? Hare Krishna. So I'm going to end the meeting in 2 minutes. Those who wants to give the number, please leave your number in chat box, or you can
contact me. I have given my number with that donation link. Hare Krishna. Hare Krishna, Jayam Kirti, Prabhuji. This chanting is only for adults, Prabhuji, not for kids. Yeah, you have asked for your daughter, right? Yes, Jayanti Shanai, Rita Gupta. Rita Gupta, please give me your number. Yes, Jayanti Shanai, I'll send you the bank details. I have noted down your number. I'll send you the bank details. Thank you. Thanks, everyone. I'm going.